सै गुरुवायुरपाचरणं दशकम् अञ्चर् विराल्पुरुषोत्पत्ति व्यक्ता व्यक्तमिदं न किञ्चिदभवत् प्राक प्राक्प्राकृदप्रक्षये मायां गुणसाम्यरुद्धविकृतौ त्वय्यागदायां गदायां लयं नो मृत्युश्च तदा मृतं च समभूत् नान्होन्न ना रात्रे स्थितिः तत्रेकस्त्वमशिष्यधा किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारधि मेयुषित्वयि तदा निर्लीनता तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठदां नो चेर्किं गगनप्रसूनसदृशां भूयो भवेत्सम्भवः एवं च द्विपरार्थकालविगदा पीक्षां बिभ्राणे द्विचुक्षुभे त्रिभुवनी भावाय माया स्वयं मायादखलु कालशक्तिरखिला दृष्टं स्वभावोपि च प्रादुर्भूय गुणान् विकास्य विदधो तस्या सहाय क्रियां माया सन्निहिदो अप्रविष्टवपुषा साचीदिगीदो भवान् भेदैस्तां प्रदीपबिम्बदो विविसिवान जीवो विनयवा बरह कालादिप्रतिबोधिताथ भवता सञोदिता च स्वयं माया सा खलु बुद्धितत्वमसृजत् योऽसौ महान् उच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेस्मिन् सविकल्पबोधकमहं तत्त्वम महान्खल्वसो संभुष्टं त्रिगुणैस्तमो दिबकुलं विष्णुः भवप्रेरिणान सोहं चतुगुणक्रमात् त्रिविदतां आसाद्य वैकारिगो भूयस्तैजसदामसो इदिभवन देवानिन्द्रियमानिनो कृद दिशा वातार्कपाश्यश्विनो वन्नीन्द्राच्युतमित्रगान् पितुविधि श्रीरुद्रशारीरकान् भूमेन्मानसबुद्ध्यहं कृतिमिलच्चित्ताख्यवृत्यन्विदम् तच्चरणं विभो तव बलात् सत्वां शयेवासृज जातस्तैजसदो दशेन्द्रियगणः तत्तामसां चात्पुनः तन्मात्रं नभसो मरुत्पुरपदे शब्दो जनित्वत् बलात् तद ससर्जिदविभो ततो मारुदं तस्माद् रूपमदो तोयं जगन्धं मही एवं माधव पूर्वपूर्वकलनात् आद्याद्यधर्माणिदं त्वमेव भगवन् प्राकाशयस्तामसा एदे दे भूतगणास्तथेन्द्रियगणाः देवाश्च जाता प्रथं नोषेकुर्भुवनाण्डनिर्मिदिविधौ देवे त्वं नानाविधसूक्तिभिर्नुतगुणः गुणः चेष्टाशक्तिमुदीर्यतानि खडयन् हैरण्यमण्डं व्यधाह अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठ सहस्रं समाः निर्भिन्दन् न हृदाश्च दुर्दश जगद्रूपं विराडाह्वयम् साहश्रीकरपादमूर्धनिवहैः निःशेषजीवात्मवो निर्भादोऽसि मरुत्पुराधिप स मां त्राय स्वसर्वामयान् श्रीगुरुवायुरपाशरणम्